सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। शिवपुरे शिवराजः नाम कश्चन दरिद्रः आसीत्। सः प्रतिदिनमपि श्रद्धया भक्त्या च देवालयं गत्वा देवं नमस्कृत्य आगच्छति स्म। तस्य गृहस्य पुरतः सञ्जीवः नाम कश्चन आपणिकः आसीत्। सः महान् धनिकः। सः अपि देवालयं गत्वा प्रभूतं धनं व्ययीकृत्य पूजां कारयति स्म। तद्दृष्ट्वा शिवः निराशतां प्राप्य अचिन्तयत्, देवेन प्रायः मादृशः दरिद्रः नैव अनुगृह्यते इति। एकदा तं देवालयं प्रति कश्चन साधुः आगतवान्। शिवराजः तेन मिलित्वा अवदत्, श्रीमन्, महता वैभवेन पूजां कारयितुम् अहं न शक्नोमि, तस्मादेव सः देवः मां न अनुगृह्णाति इति। तच्छ्रुत्वा सन्यासी हसन् अवदत्, भवान् श्वः देवाय नैवेद्यम् आनयतु, भवतः नाम्ना विशेषपूजाम् अहं कारयिष्यामि इति। तत्समये तत्र आगतः सञ्जीवः अपि अवदत्, पूज्याः, अहमपि सुपाकं कारयित्वा नैवेद्यम् आनेष्यामि, कृपया मम नाम्ना अपि विशेषपूजां कारयतु इति। उभयोः अपि नाम्ना विशेषपूजां कारयिष्यामि, अलं चिन्तया इति अवदत् सन्यासी। तदनन्तरदिने शिवराजः कार्यं कृत्वा सम्पादितं धनं सङ्गृह्य तेन वस्तूनि आनीय स्वयमेव श्रद्धया पाकं कृत्वा देवाय नैवेद्यम् अर्पयितुं गृहात् प्रस्थितवान्। तस्मिन्नेव समये सञ्जीवः अपि गृहात् प्रस्थितवान्। मार्गे कश्चन रुग्णः ताभ्यां दृष्टः। सः रुग्णः मार्गे पतित्वा जलं जलम् इति क्रन्दन् आसीत्। तस्य स्थितिं दृष्ट्वा शिवराजः करुणायुक्तः जातः। आत्मना सह स्थितं सञ्जीवं सः अवदत्, श्रीमन्, एतस्मै किञ्चित् आहारं दत्वा गच्छाव इति। तत् श्रुत्वा सञ्जीवः, एतत् नैवेद्यं देवाय सज्जीकृतम्, एतत् अन्यस्मै न दातव्यम् इति उक्त्वा ततः अग्रे गतवान्। शिवराजः तु आत्मना आनीतस्य आहारस्य अर्धभागं रुग्णाय दत्त्वा अग्रे गतवान्। तत्र कश्चन बुभुक्षितः बालकः रुदन् तेन दृष्टः। शिवराजः शिष्टम् अर्धभागं तस्मै बालकाय दत्त्वा देवालयं गतवान्। तावता सन्यासिना उक्तः पूजासमयः अतिक्रान्तः आसीत्। शिवराजस्य हस्ते नैवेद्यं किमपि न आसीत्, अतः तस्य मुखं म्लानं जातमासीत्। सञ्जीवः पूजां समाप्य तृप्त्या स्थितः आसीत्। श्रीमन्, देवस्य अनुग्रहाय या योग्यता आवश्यकी सा मयि नास्ति इति भाति, तस्मादेव भवदुक्ते समये नैवेद्यम् आनेतुमहं न शक्तः इति अवदत् शिवराजः। ततः सः प्रवृत्तां घटनां सर्वामपि विवृतवान्। सः रुग्णः नान्यः नष्टस्य स्वपुत्रस्य अन्वेषकः राजकुमारः एव सः। किञ्चित् कालानन्तरं तेन स्वास्थ्यं प्राप्तं। तावता पुत्रः अपि तेन प्राप्तः। पुत्रम् अन्विष्य आगतः राजकुमारः कृतस्य उपकारस्य फलरूपेण शिवराजाय प्रभूतं धनं दत्तवान्। तस्मात् शिवराजः दिनाभ्यन्तरे महाधनिकः जातः। एतद् दृष्ट्वा सञ्जीवः तस्मिन् असूयां प्राप्नोत्। सः सन्यासिसमीपं समागत्य अपृच्छत्, श्रीमन्, शिवराजेन तु पूजासमये न उपस्थितमेव, भगवते नैवेद्यम् अपि न अर्पितम्, अहं तु विशेषपूजां कारयित्वा उत्कृष्टं नैवेद्यं समर्पितवान्, तथापि देवेन अहं न अनुगृहीतः, एवं किमर्थम् इति। तदा सन्यासी अवदत्, देवः देवालये शिलारूपेण मूर्तिरूपेण वा न भवति, सः जनानां हृदये भवति। शिवराजः तद् ज्ञात्वा प्रतिफलनिरपेक्षतया प्रतिदिनं जनसेवां करोति स्म, अतः एव भाग्यवशात् तेन भगवदनुग्रहः प्राप्तः। इतः परं वा भवान् दीनानां, दरिद्राणां, रुग्णानां च सेवां करोतु, तस्मात् देवः भवतः विषये अपि सन्तुष्टः भवेत् इति।